षष्ठः पाठः सः स्वप्नोऽपि पुष्पितः। आमुखम्। केरलेषु बहवः समाजोद्धारकाः आसन्। तेषु श्रीनारायणगुरुदेवः, चट्टम्बिस्वामी, अय्या वैकुण्ठस्वामी, कुरियाकोस् एलियास् चावरा, मुहम्मद अब्दुर्रहमान साहिब, वक्कम अब्दुल खादर मौलवी इत्यादयः प्रमुखाः भवन्ति। एतेषु अन्यतमम् अय्यङ्कालिनम् अधिकृत्य विरचितं नाटकं भवति अयं पाठ्यांशः। नेपथ्ये। भूमिका। अयि भोः कलास्वादनतत्पराः, ज्ञानसम्पादनाय सर्वेषाम् अधिकारः अस्त्येव। तथापि एकस्मिन् काले केरलेषु ज्ञानार्जनाय सर्वेषाम् अधिकारो नासीत् इत्येव सत्यम्। तादृशस्य सामाजिकस्थितिविशेषस्य निर्मूलनाय अय्यङ्कालिमहाशयेन कृतः प्रयत्नः एव अत्रत्यः प्रतिपाद्यविषयः। वयमारभामहे नाटकमस्माकं। सः स्वप्नोऽपि पुष्पितः। प्रथमरङ्गः। ऊरुटम्बलं विद्यालयाङ्गणं। पार्श्वे गच्छन्तः अध्यापकः, छात्राश्च। अर्धदग्धा दीर्घपीठिका। नेपथ्यगीतम्। विनुः सकौतुकम्। अहो पश्य पश्य अर्धदग्धां दीर्घपीठिकाम्। नन्दा ससंशयम्। आम्, किं नु खल्विदम्? अध्यापकः प्रेक्षकान् वीक्ष्य तत्तु किमिति बोधयामि। पुरा। अध्यापकः छात्राश्च वेदिकायाः अन्तः प्रविशन्ति। द्वितीयरङ्गः। भूप्रभोः नेतृत्वे कृषिकर्मसु व्यापृताः कृषकाः। लवनगीतम्। ऋषभशकटध्वनिः। ऋषभशकटात् अवतीर्य अय्यङ्कालिः क्षेत्रं प्रविशति। अय्यङ्कालिः। भोः सुहृदः, आयान्तु, सर्वे अक्षरमालां पठन्तु। भूप्रभुः। साश्चर्यं। किं मया श्रुतं? तिरस्कृतानां जनानाम् अध्ययनमिति वा? अय्यङ्कालिः सगौरवं। प्रभो, कियत् कालतः वयम् अभ्यसितुम् इच्छामः, जानासि किम्? भूप्रभुः सोपहासं। युष्माकमिच्छा निष्फला एव। अय्यङ्कालिः सप्रतिषेधं। तर्हि वयं तत् प्राप्तिपर्यन्तं यतिष्यामहे, तावता कृषिकर्म न करिष्यामः। कृषीवलः सगौरवं भूप्रभुं प्रति। न केवलं भवादृशानाम् अस्मदादीनां च अधिकारोऽस्ति अध्ययने। भूप्रभुः सोपहासम्। असम्भाव्याः खलु इमे स्वप्नाः। ह ह ह। अय्यङ्कालिः सगौरवं। प्रभो, अस्माकं पुत्राणाम् अध्ययनार्थं सर्वकाराणाम् आदेशः अस्ति। भूप्रभुः सक्रोधम्। आदेशो वा? आनय तव पुत्रान्, किं भविष्यतीति पश्यामस्तावत्। भूप्रभुः वेदिकायाः अन्तः प्रविशति। अय्यङ्कालिः कृषीवलान् प्रति। भोः सुहृदः, वयं सर्वे अध्ययनात् निरुद्धाः। इयं पञ्चमी। अस्याः अध्ययनाय अवसरः कल्पनीयः। अहमेनां नेष्यामि। कृषीवलाः सोत्साहं। क्व नेष्यति भवान्? अय्यङ्कालिः समन्दहासम्। ऊरुटम्बलं विद्यालयम्। निष्क्रान्ताः सर्वे।